ஸ்ரீ குருபியோ நமக. அனைவருக்கும் நமஸ்காரம். யக்ஞ வராக கவி என்பவர் காஞ்சி பெருந்தேவி தாயாரை போற்றி இயற்றியது ஸ்ரீ லக்ஷ்மி சதகம். இது 107 ஸ்லோகங்கள் கொண்டது. இதை பக்தியுடன் சொல்பவர் கேட்பவரது இல்லத்தில் லக்ஷ்மி கட்டாட்சம் நிலைக்கும், வறுமை தரித்திரம் நீங்கும், வீட்டில் செல்வம் பெருகும் மற்றும் உணவு பற்றாக்குறை இல்லாமல் போகும், கவலைகள் நீங்கும், மன அமைதி நிம்மதி கிடைக்கும், திருமகளின் பரிபூரண அருளால் சர்வ மங்களம் உண்டாகும். நாம ஸ்லோகத்தை பார்க்கலாம். ஸ்ரீ லக்ஷ்மி शतकम् आनन्दम् दिशतु श्रीहस्ते गिरौ स्वस्तिदा सदा मह्यम् या कौतुकम् विदत्ते सा कृतेनावलोकनेन हरेः आनन्दम् दिशतु श्रीहस्ते गिरौ स्वस्तिदा सदा मह्यम् या कौतुकम् विदत्ते सा कृतेनावलोकनेन हरेः यन्नाम कीर्तनीयम् श्रीर्इत्यादौ प्रियम् हरेर्नाम्नाम् सा मे समस्तजननी सन्ततमुद्याय भूयसे भूयात् श्रीवरदेश्वरदयिते वाञ्छामि त्वां यथामतिस्तोतुं स्वल्पोऽपि डिम्बजल्पो मातुः प्रीतिं कथं न सञ्जनयेत् मुररिपुमोहनदाम्ने मूर्तिविनिर्धूतविस्फुरद्देम्ने दिविशदमेय विभूम्ने लक्ष्मीनाम्ने परं नमो भूम्ने करिगिरिनायककान्ते दान्तजनस्वान्त पङ्कजनिशान्ते मयि भव मरणाश्रान्ते करुणां शरणागते कुरु प्रगुणां वाचाम् अकृत्रिमाणाम् अपि मुनिमनसामगोचरे देवी त्वद्वर्णने मदीयां काङ्क्षां सफलां करोतु ते करुणा मा कद्विदुबिम्बास्ये मङ्गलसौम्या कृते गुरुश्रोणी भृगुनन्दिनि मन्दगते रोमलताखे जयाब्धिकुलकेतो धन्यं प्रसूनगर्भं दम्मिल्लं देवि तावकं मन्ये प्रसवशरेणन्यस्तं तूणं बाणौगपूर्णम् अर्णवजे त्वत्केशपाशशोभा परिमोषाणां फलं पयोदानां देवि तटिद्गुणवन्दो नोदनम् अनिलैर्पलायनं दिक्षु निन्दति नीरदिकन्ये कचनिचयस्ते कलापिनं कान्त्या अस्यति बर्हं न कथं भुजङ्गवृत्तिश्च पक्षपाती च जयतु विपक्षं पद्मे बर्हिनवर्हं त्वदीयकेशबरं त्वत्कान्तस्य सपक्षं घनमपि कान्त्या कथं पराकुरुते वर्हं विगर्हिताभं शस्तेनानेन केशहस्तेन मत्वा भवन् मयूरा मन्दाशा जीविते वृतविशाषाः दिव्याम् अम्बुदिकन्ये दृष्ट्वा केशश्रियं तवाम्बोदाः आरुह्याद्रिश्रेष्ठं कुरुते त्रपयेव जीवनत्यागं सिन्दूरसुन्दरी ते पद्मे सीमन्तपद्धतिर्विभाति वर्षावलाहकस्था विद्युल्लेखेव वीतचाञ्चल्या वेणीम् अम्बुदिकन्ये भृङ्गश्रेणीम् इव स्फुरन्ति ते शम्बरवैरिकृपाणीं शङ्केमाणापहारिणीं शौरेः बालेनाभिमुखेन प्रतिमाकाङ्क्षीं तवेन्दुरम्बुदिजे अर्धाकृतिः कलाभिः पूर्णो भवति क्रिया समभिहारात् कर्णावतं स लक्ष्मी कलयति कमले विशालदृष्टिस्ते नीलोत्पलस्य कृत्यं किमिति श्रुतिमूलशालिनी चिन्त्यं वन्दीकृतं कटाक्षैः इन्दीवरमेतद् इन्दिरे श्रवसि न्यस्तं पुनः पुनस्तत् नित्यं शङ्कीव वीक्षते चक्षुः नयनम् उदञ्चत्करुणं नानाशृङ्गारमङ्गलाकारं देवि त्वदाश्रितानां कर्णम् अतिक्रम्य काङ्क्षितं दत्ते कल्लोलिनीशकन्ये त्वल्लोचनकान्तिलिप्सया किं वा द्विजराजपादसेवां जीवन् जीवः करोति सर्वोऽपि
स्फुरति तव श्रुत्यन्ते पतिरिति यत्प्राहुरम्बवेदविदः श्रुत्यन्तमेति तत्ते दृष्टिर्कान्तावलोकनासक्ता उल्लङ्घितश्रुतीनाम् उदधि सुते शोभनं न कीर्तिं मृषा येन तवेदं व्यक्तं श्रुतिपथमुल्लङ्घ्य शोभनं नयनं श्रुत्यन्ते कृतवसतिः पाद्मरुचिन्ते प्रकाशयन्त्यब्जे परमार्गदृष्टिसृष्टां दृष्टिरियं वैष्णवी च दूषयति देवि निमित्तगुणस्य क्वापि न दृष्टं हि कार्यसङ्क्रमणम् अनृतम् इतीदं वचनं यद्वद् अपाङ्गादनङ्गसद्भावः आद्यावतारशोभाम् अङ्गीकुर्वाण सात्मनाथस्य निरुपमसुषमं को वा चक्षुस्तव देवि दक्षिणस्तोतुम् असृजत्कमलं दाता तुलनां देवी क्षणस्य ते वाञ्छन् असदृशभावात् अमुना नाम प्राप्तं जलजमित्युचितं लोकजनन्यति भास्वत् लोचनशपरी विराजमानन्ते कान्तं नासावंशं केतुं मदनस्य केन शंसन्ति त्वन्नासिकात्तगन्धः त्रपये वागो मुखस्तिलप्रसवः मुकुरश्रूणि प्रायु मुञ्चति मातर्मरन्दविन्दुमिषात् नासामौक्तिकमेतत् मन्ये वाराणसी कन्यके धन्यम् तव मुखताराधिपतेः कामादेकं कळङ्गमङ्गगतं मुक्तोत्पत्तिस्थानं सरसिजमिति यत् समस्तकविसिद्धं तद्व्यक्तीकरणन्ते नासा मुक्ता फलस्य देवि फलम् परिभूतकुन्दकुसुमं भासानासाग्रभास्वरं पद्मे मुक्ताफलं मुरारेः मोहनगुडिकेव मान्मथी भाति भासा विराजमानं नासा मुक्ताफलं मम स्फुरति अम्ब तवानन पद्मे स्मितरुचिहंसी प्रसूतमण्डमिव दुर्वृत्तः खलु लोके कमले कुर्यात् सतां तिरस्कारं नित्यसुवृत्तेन कथं नासामणिना सतां तिरस्कारः कर्णेन तेऽब्धिकन्ये ताटङ्कादिः प्रतीयते शोभा कर्णस्य हि स्वभावः श्रीमन्तं यत् स्वमाश्रयं कुरुते तर्को ममाब्धिकन्ये हाटकताटङ्कचक्रमर्क इति यद्येतद्येष न स्यात् कर्णासक्तिः कथं भवेदस्य भाति कपोलः कमले पत्युशृङ्गारमणिमयादर्शः प्रतिफलिततन्मुखोऽयं हृदयिव सोदो विकस्वराम्बुरुहः मधुरवचो गणनायां मातस्त्वद्गीरभूदियं प्रथमा नैव द्वितीयवार्ता कोकिलवादे कुतोऽनु पञ्चमता साम्याभिलाषदोषं सम्मार्ष्टुं त्वद्गिराचिरादिक्षोः चक्रे पञ्चशरस्तं चापाणम् अनापदेशतः प्रणतम् अर्णवकन्ये धन्याम् आकर्णयतस्त्वदीरितां वाचं शुकपिकवचनश्रवणं श्रुतिपुटकटुदेवि कस्य वा न भवेत् कस्य गिरस्ते श्रोतुः कमले वदनारविन्दकन्दलिताः न भवेन्महती प्रीतिः नारदमेकं विना मुनीशानम् मकरन्दासूनरसाः शुकपिकवाचोऽपि वितस्वरायेन वीणाः परिवादिन्यः तेन किलाब्जे तवोपमानगिराम् अम्बाभिजातवाणी धनरसमाधुर्यचौर्यकारी ते अतिमर्दना सहिष्णुः मुषितरसानेश मुञ्चति वेक्षुः नीरत एव मरन्दो भाव्यश्रवणे तवाब्धिजे वाचां स्वादित एव सुधायाः स्वाद्येति ख्यातिरपि न माधुर्यात् अदरेण बन्धुजीवं
मुखतः प्राभादिकञ्च राजीवं दूरीकरोषि किं वा देवि त्वं सर्वजीवकरुणार्द्रा अन्ते वसन् द्विजानाम् अवदातानामतिस्फुरद्रूपः अम्ब तवादिकमदरो बिम्बप्रतिबिम्बयोग्योऽभूत् सन्ततपल्लवयोगी मुक्तिर्न शुचेरपीति वाङ्मिथ्या देवि तवाधरपल्लव संयोगेध्यमला द्विजा मुक्ताः तव तटिनीपतिकन्ये द्विजपटली वदन शुक्तिमुक्ता श्रीः अतनुयशो बीजानाम् अङ्कुरपङ्क्तिः परिस्फुरन्तीव वदनं सुधाकरस्ते वारिधिकन्ये न तत्र सन्देहः वचनापदेशमेतत् नो चेदमृतं कथं ततः प्रभवेत् भ्रूयुगलं भृगुतनये कुसुमशरस्येव सव्यसाचितया आरोपिताक्षिबाणं कोदण्डद्वन्द्वमिति मतिं दत्ते अब्जद्वयमपि विजितं तव कमले वक्त्रशोभया तत्र अम्बरमेकं शरणं शम्बरमपरं च सत्वरं प्रापत् चन्द्रो भवद्विषादी चारुमुखं देवि तावकं वीक्ष्य कुक्षिगतं गरमस्य प्राहुः पङ्कं कळङ्कमित्येके विजितस्त्वन्मुखकान्त्या देवि निराशो निशाकरो जीवे भृगुपतनं कुरुते सौ अस्तमथ व्याजतोन्वकं तूर्णम् अम्बयतस्ते नितराम् आननकान्त्या तृणीकृतश्चन्द्रः आतः किल तृणबुद्ध्या मुञ्चति नैनं मृगः कदाचिदपि देवि तवाननतुलनाम् अभिलषतां सागसां सरोजानां मज्जनमप्सु च बन्धः शैवलपाशेन षट्पदैः प्रसृतिः द्विजराजस्याप्यब्जे त्वद्वक्त्रेणोपमानरहितेन समताभिलाषदोषात् दोषाकरता विदो दुरन्ताभृत् पद्मे परस्वहरणं दोषायेति प्रभाषणं मिथ्या अपहृत्य राजलक्ष्मीम् अपदोषं यद्विभाति ते वक्त्रे निर्जित्य नीरजातं निखिलं मुरवैरिसुन्दरिमुखेन आसनमाकलितन्ते नूनं पद्मासनासितेनैव त्वद्वदनाभिभवोद्यत् तापातिशयं दिवानिशं पद्मम् अम्बसि वासं कुरुते नूनं तस्यापनोदनायाब्जे सन्ततमित्रविरोधी दोषासक्तः कलङ्कवाणिन्दुः तव वदनेन कथं वा कमले कल्याणगुणभुवातुल्यः देवि तवाननचन्द्र प्रसादभिक्षाटनेन राजापि पूर्णश्चन्द्रिकयाहो जीवन् जीवस्य तृप्तिमातनुते त्वत्कण्ठकान्तिभाग्यं दृष्ट्वा शङ्खा सहस्रशो देवी तल्लाभाय पयोदेहे अन्तं गत्वा चिरं तपस्यन्ति कण्ठेन ते हृतश्रीः कमले विमलोऽपि सन्ततं कम्बुः गुमुगुमुनिनदव्याजात् क्रोशति राज्ञा पुरः समयदर्शी त्वत्कण्ठकान्तिजनितं भञ्जनमाख्यातुमुद्यता जलजाः विस्तृतजनशब्दतया पद्मिन्यां रेडयन्ति बम्बमिति कम्बुभ्रमेण कण्ठं चक्रभ्रान्त्या नितम्बबिम्बमपि परिमृशति ते कराभ्यां पतिरति दुर्भेदशङ्खचक्राभ्यां बाहुशिरीशमाला मार्दवकी तन्दुमर्दने राहु सेतु समग्रशोभा सिन्दोर्मन्ये समुद्रकन्ये ते अतिसुरभिः करपद्मो वाञ्छितदानैर्न केवलं गन्धैः वारिधिपुत्रिवदान्यं कविमुक्तं देवि कल्पमातनुते देवि करेण भवत्या दत्तसमस्तेप्सितेन भक्तानां स्पर्शनदूरीकरणं
सोदरगीर्वाणशाकिनामुचितं देवि तवाननभासा परिभूतः पर्वचन्द्रमानूनं तेन हि शश्वत्परिधि व्याजप्राकारमद्यास्ते पद्मकुलं परिभूतं पद्मे त्वत्पाणिपद्मरागेण तत्प्रेक्षितं सदैकं त्वत्पाणिं सेवते सरोजातम् अनुदिनमर्काभिमुखम् वनभुवि शैवालवल्कलं कमलं तप्त्वा तपोति तीव्रं प्रापत्वत्पाणिपद्मसाधर्म्यम् हारा विभान्ति गौरा हरिदयिते ते मुखोडुराजस्य सेवार्थमागतानां ताराणाम् इव गणाः पुरोगाणां हारलता तव पद्मे सुकुमारस्याङ्गभूकुमारस्य क्रीडामृणालडोला शङ्खाम्नाङ्कूरयत्यसौकस्य तव कुचगिरितटवासी कृतरोमावळीनकन्यकास्नानः कश्चन मुक्ताहारो योगी वा भाति नित्यशुद्धात्मा उन्नतिम् उरोजयुग्मे पद्मे दृष्टैव पर्वतास्त्रपया उददौ चिरं निलीना भीत्या शक्रादिति प्रथामात्रं तव कुचकुम्भद्वन्द्वे बद्धस्पर्धानि दाडिमफलानि तुलनाहीनाकीराः तुण्डैरेतानि खण्डयन्त्यब्जे कोदण्डस्य पुरारेः उद्दण्डस्यापि हन्तबाणस्य कबलीकुरुते मानं युगलीकुचयोस्तवेन्दिरे युगपत् सन्ततमुक्ताहारौ अपि तव पीनौ पयोदरौ बातः तेन कथं पीनत्वं देवि भवेत् रात्रिभोजने मानं कनकमहीधर गौरव कबलीकरणादिवाति पीनमपि मुक्ताहारवदास्ते स्तनयुगलं देवि तावकं चित्रम् इति किल दर्शनरीतिः कार्यमुपादानकारणाभित्रम् देवि तव स्तनकुम्भौ चक्राभिन्नौ कथं न दृश्येते कलयति दण्डः कलशं सर्वैर्बहुशः श्रुतं च दृष्टं च जननि तव स्तनकलशो जनयति मधुवैरिमाणदण्डमहो सर्वारीणां जेता दुर्वारेणैव देवि चक्रेण हन्त कथन्ते विजितः कान्तो वक्षोरुहात्मचक्रेण कल्लोलिनीशकन्ये कलये रोमावलिप्रभेदेन तव कान्तिवार्धिमध्ये नवजलदश्यामको हरिष्येते नाभि सरोवनान्तः क्रीडन्मदनद्विपादिपोक्षिप्तां शैवालवल्लरीं ते रोमलतां देवि कथयन्ति मध्यः प्रथमं मानं महितगुणौगस्तवानुमानमपि वपुरप्युपमिति शब्दं दूरीकुरुतेऽम्बकेन वर्ण्यासि तव कुचकुम्भस्य गुरोः अन्तेवासि विवेकहीनस्य दर्शनयोग्यो नाभूत् मध्यस्ते देवि नास्ति वादरतः प्रत्यक्षाविषयत्वात् अतिरिक्तत्वात् अनङ्गजनकत्वात् देवि बलिश्रीभजनात् मध्यस्ते कान्तविभ्रमं तनुते चिन्तामणिवादस्ते करयोर्दशिकामशास्त्रवादोब्जे मध्ये मायावादो गौरववादः पयोदरद्वन्द्वे महदनुपरिमाणगतं विश्रान्तं देवि तारतम्यं ते वक्षोरुहे च मध्ये नव्योमादौ न चापि परमाणौ कठिनात्मकः कुरुते सर्वं कमले कृतं सनामि गतं दृष्टमितीदम् उरोजे मद्यं कृशमेव कुर्वति स्पष्टं तुङ्गपयोदरशैल द्वन्द्वोद्वहनेन सन्ततं देवि पश्यामि कार्यमुचितं मध्यस्य श्रीमतोऽपि ते मातः तव रोमराजि यमुना
नित्यस्पीतेऽपि मध्यदेशेऽस्मिन् क्षामकथा कथमब्जे नाभि सरसि परिष्कृतेऽपि सदा रोमावळियूपदण्डे चितपशुं बद्धुमम्बते पत्युः सम्पादिते वरषणा त्रिवळिमिषेणाङ्गजन्मनाद्वरिणा आभाति नाभिरब्जे तव तनुजनुषा निषादवीरेण पातयितुं हरिचित्तं मत्तभं संवृतो यथा गर्तः शङ्के तवाम्बनाभिं शम्बररिपुना विजित्य दैत्यारिं रोमाळिनीलरत्नस्तम्भ निकाताय संवृतं वभ्रं निवसन्ति ये दिकाञ्ची प्रायः शुद्धा भवन्ति ते मुक्ताः इति मणिरशनां विकसन् मुक्तावल्याम्बदर्शयस्यद्धा अवनतमौलिरियं त्वाम् अञ्जलिमभिनीय कुसुमकोशमिषात् रम्भा तवोरुविजिता सम्भावयतीति मे तर्कः कुम्भीन्द्रकुम्भवृत्तं जानुद्वन्द्वं तव प्रतिद्वन्द्वं हन्त हरेरपि धैर्यं हरते दुर्दर्शमब्धिराजसुते जङ्गानिषङ्गशङ्काम् अङ्कुरयत्यङ्गजन्मनो देवी तत्खलु तदग्रभागे पञ्चशरस्फूर्तिमङ्गुलिव्याजात् तव पदभावः प्राप्तः तामरसेनेति नात्र सन्देहः कथमन्यथा स योगो भावी कान्तेन हंसकेनाब्जे पादतले परिदृश्यं पद्मे रेखात्मना स्वयं गूढं तव चरणश्रीमिक्षा चरणं विददाति सज्यमम्बुरुहम् अर्कोऽपि यस्य भजनात् अजनि श्रीमाननेन जनितश्रीः पद्मं कथं नु तुलनाम् अर्हति पादेन तावकेनाब्जे जलजं कृतसङ्कोचं द्विजराजस्तापि दर्शने देवी मानितमधुपं शिरसा कथमधिरोहित पदेन ते तुलनाम् साम्राज्येम्बुरुहाणां तव पदमेडेऽभिषिच्यमानमिव जानुस्मृतां जनानां हेतुः सञ्चिन्तितार्थसिद्धीनां मदनदरी जनकबरी नलिनैर्उद्यन्मरन्दसंसारे पातु पराकृतपद्मं मातुर्जगतां पदाम्बुजातं मां सम्भावितापचारं ज्ञानाज्ञाना तव स्तुतिव्याजात् देवि सहस्वदयालो देहि मम श्रीपतौ परां भक्तिं सम्भावितापचारं ज्ञानाज्ञाना तव स्तुतिव्याजात् देवि सहस्वदयालो देहि मम श्रीपतौ परां भक्तिं जगति ख्यातिरशेषात् त्वकुलेयेति सर्वसिद्धान्तं जननि कथन्ति ख्यातेः उत्पत्तिः श्रूयते पुराणादौ जगति ख्यातिरशेषात् त्वकुलेयेति सर्वसिद्धान्तं जननि कथन्ति ख्यातेः उत्पत्तिः श्रूयते पुराणादौ यज्ञवराहः श्रीमान् वाधूलं बालजो धीमान् लक्ष्मीशतकमतानीत् अक्षीणानन्दकन्दळीकन्दं यज्ञवराहः श्रीमान् वाधूलं बालजो धीमान् लक्ष्मीशतकमतानीत् अक्षीणानन्दकन्दळीकन्दम् आनन्दं दिशतु श्रीहस्तिगिरौ स्वस्तिदा सदा मह्यं या कौतुकं विदत्ते सा कृतेनावलोकनेन हरेः इति श्रीयज्ञवराहकृतं श्रीलक्ष्मीशतकं सम्पूर्णं श्रीगुरुभ्यो नमः हरिः ओम्।